ായണ അഖി കു ഭഗവന്നമസ്തായീയം ദശകം ഇരുപത്തി അഞ്ച് നരസിംഹാവതാര സ്തംബേഘയതോ ഹിരണ്കിപോ കർണൂർണയൻ പൂർണജറ गोरस्तवा भूद्रवः श्रुत्वायम् किल दैत्यराजहृदये पूर्वम् कदाप्यश्रुतम् कम्भञ्चन सम्बपादचरितोऽप्यम्भोजभूर्विष्टराद् दैत्ये दिक्षु विसृष्टच्चुषि महासंरम्भिणि म्बरः सम्भूतम् न मृथात्मकम् न मनुजाकारम् बपुस्ते विभो किम् किम् भीषणमेदमल्बुदमिति व्युद्भ्रातचित्ते सुरे विस्फूर्जथवलोघ्ररोमविगसत् दुष्मा समाजृम्बदा स्वर्णसवर्णगुण ददिरूचाचम् सडाकेसर प्रोत्कम्ब प्रनिकुम्बिताम्बरमहो जीयातवेदम् वपुः व्याप्तव्याप्त महादरी सहमुहम् गड्गोग्रवर्घन् निर्गम दृश्यमानसुमहादंष्ट्रायुगोडामरम् उल्सर्पद्वलि भङ्गभीषणहनुम् ह्रस्वस्तवीयस्तरग्रीवम् पीवरदोषतो गदनः क्रूरांशु दूरोल्बण प्यौमो लङ्गि प्रध्वाननिर्धाविदस्पर्धालुप्रदरम् नमामि भवदः तन्नार सिंहम् वपुः। नूनम् विष्णुरयम् निहम्यमुमिति प्राम्य कदाभीषणम् दैत्येन्द्रम् समुपान्द्रवन्दमदृदाः दोर्भ्याम् पृदुभ्याममुम् वीरो निर्गलितोदगलकौ गृह्णन् विजित्यश्रमान् व्यावृह्णन् पुनरापपादभुवनग्रासोऽद्यदम् त्वामहो ब्राह्म्यन्दम् दिदिचादमं पुनरपि प्रोद्गृह्य दौर्भ्यम् द्वारे द्वारियुगे निपात्य नगरान् वच्छो वक्षो भुवि निर्बिन्दन्नदी गर्भ निर्भरगल द्रक्ताम्बु बद्धोत्सवम् पायं पायमुदैरयो बहुजः संहारि सिंहार सिक्तो न मद्वक्ष्मणि प्रत्युत्पत्य समस्तदैत्यबलीम् चाखाद्यमाने त्वयि व्यालोलसैलोकरं विकम्पिता बुदिकुलम् व्यालोल प्रोसर्पत्कचरं चराचरमहो दुहुस्तामवस्तां ददौ मांसव पाकराळवबुषम् घोरान्ध्रमालादरम् त्वामध्ये सबमिद्धरोषमुषिडम् दुर्वार गुर्वारवम् अभ्येदुम् न शशाको बिभुवने भी दूरेऽस्तिदा भीरवः सर्वे शर्वविरिञ्जवासवमुखाः भूयो भूयोऽप्यक्षदरोषदामि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयो न कारुण्यबाराकुलः शान्तस्त्वम् करमस्य मूर्ध्नि समदाः स्तोत्रैरदो गायदः तस्या कामभियोऽपि ते निदवरम् लोकाय चानुग्रहम् एवम् नाडिदरौद्र चेष्टिदविभो सीतापनीयाभिदश्रुत्यन्त सुडगीत सर्वमगिमन्नत्यन्त शुद्धा कृते निखिलोत्तरम् पुनरहो कस्त्वाम् परोलङ्येद् प्रह्लाद प्रिय हे मरुत्पुरपदे सर्वमयात् पाहि मा प्रह्लाद मरुत्पुरपदे सर्वमयात् पाहि मा प्रह्लाद मरुत् पुरपदे सर्वमया पाहि मा नारायणा अखिलगुरो भगवन्नमस्ते हरे कृष्णा गुरुवायुरप्पा नारायणा नारायणा नारायणा